सर्वांना जय श्री कृष्ण. ओम श्री परमात्मने नमः. श्रीमद् भगवद गीता अथ दशमोऽध्यायः. श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमो वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि तथा मया न मे विदुस्तुर्गणा प्रभवन्य महर्षयः. अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादि च वेत्ति लोकमहेश्वरम्. असम्मूढः समर्थेषु सर्वपापैः प्रमुच्यते. बुद्धिर्ज्ञानं सम्मोहः क्षमा सत्यन्तरमशमः. सुखं दुःखं भवो भावो भये चाभयमेव च. अहिंसा समता तुष्टिस्तपोदानेन यशो भवन्ति भावा भूतानां मत्त एव पृथग्विधाः. महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोकैमा प्रजाः. एतां विभूतिं योगैः च विमो यो विद्धि तत्त्वतः सो विकम्पेन योगेन युज्यते नात्र संशयः. अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः. मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च. तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते. तेषामेवानुकम्पार्थमहमद्यानुचिन्तमः नाशयामि आत्मभावस्थो ज्ञानदीपेन भास्वता. अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्. आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासस्मये चैव प्रविश्य मे. सर्वमेतद्रुतं मन्ये मम वदसि केशव हि ते भगवन्व्यक्तिं विदुर्देवानदानवाः. स्वयमेव आत्मनात्मानो वेत्थ तं पुरुषोत्तम भूतभावेन भूतेषु देवदेव जगत्पते. वक्तुमर्हस्य शेषेण दिव्यात्मविभूतयः याभिर्विभूतिभिर्लोकानि महत्त्वमापि तिष्ठसि. कथं विद्यामहे योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन. भूय कथय तृप्तिर्विष्णुतो नास्ति मे वृतं. श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्यात्मविभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे. अहमात्मा गुडाकेश सर्वभूताशये स्थितः अहमादिश्च मध्ये च भूतानामन्त एव च. आदित्यानामहं विष्णुर्ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि. वेदानां सामवेदोऽस्मि देवानामस्मि वासवः. इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना. रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां. वसूनां पावकश्चास्मि मेरुश्रीहरिणामहं. रोजसायं मुख्यं मां विद्धि पार्थ बृहस्पतिं. सेनानीनामहं स्कन्दसरसामस्मि सागरः. महर्षीणां भृगुरहस्मेकमक्षरम्. यज्ञालयजपयजपयजोऽस्मि स्थावराणां हिमालयः. अश्वत्थसर्ववृक्षाणां देवर्षीणां च नारदः. वनगर्वाणां चित्ररथसिद्धानां कपिलो मुनिः. उच्चैश्रवसविश्वानां विद्धि माममृतोद्भवम्. ऐरावतं गजेन्द्राणां नराणां च नराधिपम्. आयुर्दानामहं वर्षं धेनूनामस्मि कामधुक्. प्रजनश्चास्मि गन्धर्वसर्पाणामस्मि वासुकिः. अनन्दश्चास्मि दानवो वरुणो व्यायसामहं. पितॄणामर्यमाचास्मि यमस्य यमतामहं. प्रह्लादश्चास्मि दैत्यानां कालकलयतामहं. मृगाणां च मुखेन्द्रोऽहं वैनतेयश्च पवनः पवतामस्मि रामशस्त्रभृतामहं. तुषारां मकरश्चास्मि स्रोतसामस्मि जाह्नवी. सर्गानामादिरन्तश्च मध्ये चैवाहमर्जुन. अध्यात्मविद्यानां वादप्रवदतामहम्. अक्षराणामकारोऽस्मि दन्तसामास्तिकस्य च. अहमेवाक्षरकालो भ्राताहं विश्वतोमुखः. मृत्युस्सर्वानश्चाहं भविष्यतां. कीर्तिश्रीवासवाक्यनाम स्मृतिर्मेधा धृतिक्षमा. बृहत्साम तथा सान्मां गायत्री छन्दसामहं. मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाग्रहः. युते च एतामस्मि तेजस्तेजस्विनामहं. जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं. वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः. मुनीनामप्यहं व्यासकविनां उषणा कविः. दण्डोदमयतामस्मि नीतिरस्मि जिगीषतां. मौनैश्चैवास्मि गुह्यानां ज्ञाने ज्ञानवतामहं. यच्चापि सर्वभूतानां बीजं तदहमर्जुन. तदस्ति विनायस्तन्मया भूतं चराचरम्. अन्तोऽस्तु मम दिव्यानां विभूतीनां परन्तप. एष तुद्देशतः प्रोक्तो विभूतेर्विस्तरो मया. यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव तत्तदेवावगच्छत्वं मम तेजोसम्भवम्. अथवा नैतेन किज्ञातेन तवार्जुन. विष्णव्यामिदं कृष्णमेकांशेन स्थितो जगत्. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूति योगो नाम दशमोऽध्यायः. ओम श्री कृष्णार्पणमस्तु. सर्वांना जय श्री कृष्ण.